श्रीगुरुभ्यो नमः हरिः ओ तच्चन्योरावृणीमघे गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु बेशजं शण्णो अस्तु षंशतुष्पते ओम शांति हरि ओ सहस्रशीरुषापुष सहस्राक्षस्रवादूं विश्वतो वृध्वा अत्यधृष्टत्शाकुम षय सर्भ यूतम यव्य उधा ब्रृत पशा नेनातिहति ये तावा न्य महिमा अथोजायागुस् पुरुषः पाधूस्य विश्वाभूतानि त्रिपादस्यामृधम् दिवि त्रिपाधोऽर्द्व उतै पुरुषः पाधो सेनाहवात्पुनः ततो विश्वं व्यक्रामत् शासनानशने अभी तस्माद्विराडजायत विराजो अतिपूरुषः स जातो अत्यरिचत पश्चाद् भूमिमथो पुरः यत्पुरुषेण हविष देवा यज्ञमतन्वत् वसन्तो अस्यासीदाज्यम् ग्रीष्म यद्मः शरद्दविः सप्तास्यासंभरितयः त्रिः देवा यज्ञं देवायज्ञं तन्वानाः अभग्नं पुरुषं पशुं तं यज्ञं भर्गिषिप् प्रोक्षन् पुरुषं चातमक्रतः तेन देवा अयजन्त साद्या ऋषयश्च ये तस्माद्यज्ञात्सर्वभूतः सम्भृधम् वृषदाज्यम् पशूघुस्तागुच्छक्रे वायव्यान् आरण्याङ्ग्राम्याश्च ये तस्माद्यज्ञात् सर्वगुतः ऋजः सामानि जग्निरे छन्दागुंसि जग्निरेतस्मात् यजुस्तस्मादजायत तस्मात्ष्मा तस्मा अजायन्त एके चोभयागतः तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कति धाव्यगोपयन् मुखम् किमस्य कौ बाहुः का भूरूपादाुच्यते ब्राह्मणोस्य मुखमासीत् बाघोराजन्यकृतः ऊरू तस्य यद्वैष्यः पद्भ्याम् सूत्रोऽजायत चन्द्रमा मनसो जातः चक्षोर्सूर्यो अजायत मुखागिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रीर्ष्णौद्ध्यौ समवर्तत पद्भ्याम् दिश श्रोत्रात् लोका लोकाघुम्न कोपयन् वेदाघमेतम् पुरुषम् मघान्तम् आदित्यवर्णं तमसस्तु पारि सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विबधन् यदास्ते ए दाता पुरस्ताद्यमुजायहार शक्रप्रविद्वान्भ्रवीतस्रतस्रः तमेवम् विद्वान्नमृत इह भवति नान्यः पन्ता विद्यते यनाय यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते घनाघम् मगिमानाचन्यासन्ति देवाः अद्भः सम्भूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्तत तस्य त्वष्ट्वा तत्पुरुषस्य विश्वामाजाघमग्री वेदाघमेतम पुरुषं महांतं आदित्यवर्णं तमासपरस्तात् तमेवम विद्वान् इह भवति नान्यं पन्ता विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो भगुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां परोधेमितिभेदसायतः यो देवानाम्भुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचा य ब्राह्मये रुचम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैनम्भ्राम् मनो विद्यात् तस्य देवा असन्वशे ग्रीश्च लक्ष्मीश्च पत्न्यो अघोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्याप्तम् इष्टम् अनिशान अभुम् सर्वं सर्वम् अनिशान ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ शान्ति शान्ति शान्तिः हरिः ॐ